अपन निस्कार सई सुबोजा यान बोजा तोत बन। पश्चिम बंगाले राजनैतिक हिंस्र घटनाक्रमेषु भाजपादलेन पत्रं विलिख्य राज्यस्य प्रवर्तित परिवर्तनयात्रायाः क्रमे बशीरहाट क्षेत्रे परिवर्तनयात्रायां जायमानानि आक्रमणानि आश्रित्य केन्द्रीय गृहमन्त्रिणे निर्वाचनायोगाय च कृता परिदेवना। भाजपा दलस्य राष्ट्रीय पदाधिकारिणां समुपवेशनमद्य। उपवेशने तत्संघटन संबद्ध प्रकरणानि आगामि विधानसभा निर्वाचनानि च भविष्यन्ति। समुपवेशने प्रधानमन्त्रिणा समेताः नैके पदाधिकारिणः उपस्थास्यन्ते। विदेश मंत्री एस जयशंकरः मालदीव देशस्य यात्रायां वर्तते। असौ यात्रावसरे द्विपक्षीय विषयेषु सम्भाषणम् आचरिष्यति। असौ 1 लक्षमितानि अतिरिक्तानि भारत निर्मित सूच्यौषधानि मालदीवाय समार्पयत्। महाराष्ट्र केरल सन्निभयोः राज्ययोः कोविड संक्रमणस्य नूतन प्रकरणानि सजवं समेध्य चिन्तां मेधयन्ति। केरल महाराष्ट्रयोः प्रवेशाय RT-PCR परीक्षणम् अनिवार्यम्। जापानस्य नाओमी ओसाका इत्यनया विजिता ऑस्ट्रेलियन मुक्तस्पर्धायाः महिलैकलस्य विजयश्रीः। अमेरिकायाः जेनिफर ब्रेडी च पराजिता। मिश्रित युगल विजयश्च अमेरिकायाः राजीवः चेक गणराज्यस्य च बारबोरा इत्यसौ अधिगतवन्तौ। इंग्लैंडं विरुद्ध्य 20-20 क्रिकेट स्पर्धा श्रृंखलार्थं भारतीय दलस्य घोषणा संजाता। एतदर्थं ईशान किशनः, सूर्यकुमार यादवः, राहुल तेवतिया च 19 सदस्यात्मके दले संचिताः। अभिवादये, अहमस्मि तेज प्रकाशः। अत्र भवतामत्र भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विशदय्य। पश्चिम बंगालस्थ भाजपा दलेन राज्ये मुहुर्मुहुर् समाक्रान्तायाः दलीय परिवर्तन यात्रायाः प्रकरणे निर्वाचनायोगाय गृहमन्त्रिणे अमित शाहाय च पत्रमेकं विलिखितम्। पत्रे तृणमूलं कांग्रेस कार्यकर्तृद्वारा प्रवर्तित हिंसा अथ च अवसरेऽस्मिन् स्थानीयारक्षि प्रशासनस्य निष्क्रियता समालिखिता। प्रधानमंत्री नरेंद्र मोदी नीति आयोग शासी परिषदः षष्ठोपवेशने सबलं व्याहरत् यत् सहकारी संघवादस्य आधिक्येन सार्थकीकरणार्थं केन्द्र राज्यैः सम्भूय कार्यमाचरणीयम्। असौ एतदपि प्रत्यपादयत् यत् प्रतिस्पर्धी सहकारी संघवादः न केवलं राज्याणां मध्ये प्रत्युत जनपदेष्वपि भवेत् प्रवर्तितः। अस्मिन् वर्षे वित्त संकल्पना सत्रे समुत्थापिताः रचनात्मक पदक्षेपाः सत्कृताः सन्ति। आत्मनिर्भराभियानं भारतस्य निर्माणम् एकः महत्वपूर्णः उपायाय वर्तते। अस्य उद्देश्यं न केवलं स्वस्य एव अपितु विश्वस्य आवश्यकतानां परिपूरणमस्ति। प्रधानमन्त्री प्रावोचत् यत् भारतं निजी क्षेत्रेपि पूर्णोत्साहेन साकम् अग्रे वर्धते। वर्तमान वित्त संकल्पना पत्रके आधारिक संरचनानां कृते धनावंटनमपि श्लाघनीयमस्ति। जल जीवनाभियानस्य प्रारम्भादनन्तरं 3.5 कोटितोप्यधिकेभ्यः ग्रामीण परिवारेभ्यः पाइप इति माध्यमेन जलापूर्तिः विधीयते। ग्रामाणाम् अन्तर्जालीकरणे भारत नेट इति कार्यक्रमस्य परिवर्तनकरी भूमिका वर्तते। पंचायत राज व्यवस्था तथा नगर निकायों के निर्वाचित प्रतिनिधियों को इस कन्वर्जेंस तथा आउटकम्स के लिए जिम्मेदार बनाने का भी समय आ गया है। स्थानीय स्तर पर बदलाव के लिए जिले, राज्य और केंद्र एक साथ मिलकर काम करते हैं तो परिणाम कितने सकारात्मक आते हैं, इसके लिए आकांक्षी जिलों का उदाहरण हमारे सामने है।
प्रधानमंत्री प्रत्यपादयत् यत् प्रशासनेन विभिन्न क्षेत्राणाम् उत्पादन संबद्ध प्रोत्साहन योजनाः प्रारब्धाः सन्ति येन देशे विनिर्माण वर्धनस्य उत्कृष्ट अवसराः उत्पत्स्यन्ते। राज्यैश्चापि अस्य कार्यक्रमस्य पूर्णलाभः स्वीकरणीयः। श्रीमोदिना प्रसन्नता व्यक्तीकृता यत् कोविड संक्रमण काले जनैरिदम् अनुभूतं यत् केंद्र राज्यैः सम्भूय कार्यमाचरितं वर्तते। मैं चाहूंगा कि आप इस बात से परिचित हैं कि केंद्र सरकार ने विभिन्न सेक्टर्स के लिए एक पीएलआई स्कीम शुरू की है। ये देश में मैन्युफैक्चरिंग बढ़ाने का बेहतरीन अवसर है। राज्यों को भी इस स्कीम का पूरा लाभ लेते हुए अपने यहां ज्यादा से ज्यादा निवेश आकर्षित करना चाहिए। कॉरपोरेट टैक्स की दरें कम करने का लाभ भी राज्यों ने बढ़ चढ़ करके उठाना चाहिए। नीति आयोगस्य उपाध्यक्षः डॉक्टर राजीव कुमारः प्राह यत् दैशिकार्थव्यवस्थायाः संवर्धनाय नैके पदक्षेपाः समुत्थापिताः। प्रधानमंत्री मोदी समुपवेशनेऽस्मिन् राज्यानि अध्यर्थितानि यत् तानि उत्थापितपदक्षेपाणां लाभं स्वीकुर्युः। नीति आयोगस्य कार्यकारी अधिकारी अमिताभ कान्तः कथितवान् यत् विकास विषये केंद्र राज्यान्तरा सकारात्मक सम्भाषणं सञ्जातम्। The chief ministers emphasized the need for completing the physical infrastructure. The prime minister urged the states to create their own pipelines national for the physical infrastructure, as the government of India has 110 lakh national infrastructure pipeline. The states can also create their own pipelines. The government has already announced the production linked incentive scheme, and it's for the states now to attract the investors under this scheme. And if he does that, then India would emerge as a manufacturing sort of powerhouse that we want to do it. वित्त मंत्री निर्मला सीतारमण प्रावोचत् यत् केंद्रीय वित्त संकल्पना $5 ट्रिलियन इति अर्थव्यवस्थातोपि अधिकस्य वित्त संकल्पना वर्तते। चेन्नय्याम् एकस्मिन् समारोहे असौ उदयिरयत् यद् ईंधन मूल्य वैश्विक विषयो वर्तते। अथ शिलातैल पदार्थानां निर्यातक देशानां संघटनेन ओपेक इत्यमुना सकल विश्वं निध्याय शिलातैल डीजलयोः मूल्यं सुनिश्चयम्। अमुना एतदपि भणितं यत् केन्द्रेण राज्यैश्च वस्तु सेवा करस्य समानरूपेण युक्तिसंगतं कर्तुं विचार विमर्शः करणीयः। भारतं कल्याणकर शासन व्यवस्थापकं राष्ट्रं प्रतिपादयन्ती वित्तमन्त्री प्रोक्तवती यत् प्रशासनं स्वास्थ्य शिक्षयोः पूर्णम् अवधानं कुरुते अथ च वैध पद्धत्या सम्पत्ति संकलनमपि समर्थयति। असौ प्रावोचत् यद् यदि करक्षेत्रं न वर्ध्यते चेत् देशस्य विकासः समुन्नतिश्च नैव सम्भविष्यते। अमुना एतदपि प्रोक्तं यत् प्रशासनेन अधिकाधिकं सहायकस्य भूमिका निर्वहणीया, विनियमनं च न्यूनान्न्यूनं विधेयमिति। The provision has already been made in the GST Act. There is no need for me to go and do any amendments in the Parliament. But once they agree, then if they agree on a rate, yes, all over the country there can be one fuel price, rather than Chennai is more expensive than Delhi, Delhi is more expensive than Mumbai, things like that. I'm just saying it, I don't know exactly what rate prevails, but that anomaly can be addressed if it is in GST. And there can be just one tax, which can be then shared by both center and state, rather than having it like said, states have their own, center has their own. भारत चीन देश सैन्यमंतरा लद्दाखस्थ पेंगोंग तडागस्योत्तर दक्षिणवर्ती तटाभ्यां सैन्यापवारण प्रक्रिया पूरिता। अन्य स्थानेभ्योऽपि सैन्यापवारण संदर्भे सैन्य समादेष्टिद्वयम् अंतरा दशम चरणस्य वार्ता प्रातः प्रारब्धा, या वास्तविक नियंत्रण रेखा समीपे चीन स्थित मोल्दो सीमा क्षेत्रे सा रात्रौ प्रायः पादौन दशवादने संपन्ना। यस्याः प्रमुख विषयाः प्रामुख्येन सैन्यापवारणं तदुपकरणादिकाः स्थिताः। प्रागेव रक्षामंत्री राजनाथ सिंह उक्तवान् आसीत् यत् चीनेन सह वार्ताकाले भारतीय रणनीतिः प्रधानमन्त्रिणो मार्गदर्शने सञ्जाता आसीत्। तत एवानुमतं यत् भारतं नैव दास्यति सूच्याग्रं भूमेः इति। विदेशमन्त्री एस जयशंकरः मालदीव देशस्य यात्रायां वर्तते। असौ यात्रावसरे द्विपक्षीय विषयेषु सम्भाषणम् आचरिष्यति। विदेशमन्त्रिणः समुपस्थितौ उभयोः देशयोः लोकप्रसारकयोर्मध्ये एकं महत्त्वपूर्णं साहमत्यपत्रं सञ्जातम्।
तत्रैव मत्स्य प्रसंस्करण पौरावाससंरचना निर्माण सतत विकासावसंरचना निर्माण भवन निर्माण विषयाः सहमत्येन हस्ताक्षरितानि। From fish processing to defense, from building roads to constructing housing, from public broadcasting to airport expansion and connectivity, the range of areas we are working on will further translate into reality the common vision of our leaders, Prime Minister Modi and President Solih. We jointly reviewed the ongoing Indian infrastructure projects on the 2 lines of credit worth $1.2 billion. The contract for one of the most important infrastructure projects for the construction of roads in Addu has been finalized and I believe will be signed tomorrow. This will bring tangible benefits to the people of Addu and transform lives and livelihoods in the south of Maldives. India is indeed honored to partner with Maldives in the prestigious Greater Malay Connectivity Project, the largest connectivity project ever in the Maldives. Other projects like water and sanitation for 34 islands across the archipelago, Hanimadu Airport expansion, development of the Gulifalu port, cricket stadium at Holumhale, are all progressing well. Needless to say, these projects will conform to the hallmarks of Indian development cooperation, which are transparency, full participation, and ownership of the host country and competitive pricing. कोविड-19 महामार्याः अवसरे भारत मालदीवयोः मिथः सहयोगः भूरिस्तरेषु प्रवर्तितः। विदेशमन्त्री निजयात्रावसरे देशद्वयस्य सम्बन्धान् सुदृढीकुर्वन् भारतस्य पक्षतः मालदीवस्य वित्तमन्त्रिणः स्वास्थ्यमन्त्रिणश्च उपस्थितौ 1 लक्षमितानि अतिरिक्तानि भारतनिर्मितसूच्यौषधानि समार्पयत्। During the last 1 year, we have not only worked in close coordination with the government of Maldives for COVID relief, but also looked beyond at post-COVID economic recovery, a key priority of the Maldivian government. Even while our borders were closed due to the pandemic, we continued to make special openings for our Maldivian friends for humanitarian cases like medical emergencies and education. In today's globalized and interconnected world, multilateral engagement is also very important. We have always been supportive of the larger participation of Maldives in various multilateral fora. By joining the Indian Ocean Regional Association, rejoining the Commonwealth, and playing a greater role in the United Nations, Maldives has demonstrated its value in the Committee of Nations. प्रधानमंत्री नरेंद्र मोदी सोमवासरे असम पश्चिम बंगाल यात्रायां विधास्यति। प्रधानमंत्री असमस्य धेमाजी क्षेत्रस्य शिलापाथरे आयोजित कार्यक्रमे वातितेल परियोजनाः राष्ट्राय समर्पयिष्यति। अस्मिन् कार्यक्रमे भारतीय तैल निगमस्य बोंगाई ग्रामस्थस्य तैल संशोधन केन्द्रस्य इंडमैक्स एककस्य डिब्रूगढ़स्थ मधुबनस्थस्य सेकेंडरी टैंक फार्म इत्यस्य तिनसुकियास्थ मकुमस्थ हेवड़ा ग्रामस्थस्य च गैस कंप्रेसर स्टेशन इत्यस्य च समुद्घाटनं करिष्यति। अवसरेऽस्मिन् प्रधानमंत्री अभियान्त्रिकी महाविद्यालयस्य शिलान्यासम् उद्घाटनं च करिष्यति। तत्रैव सौ पश्चिम बंगालस्थ हुगल्यां नैकरेल संबंधित परियोजनाः अथ च मोदी नो आपाड़ातः आदि क्षणेश्वरम मेट्रो रेल विस्तारम् अस्यैव खण्डस्य च प्रथम मेट्रो सेवां च राष्ट्राय समर्पयिष्यति। पश्चिम बंगाले राजनैतिक हिंस्र घटनाक्रमेषु नूतनमेकं प्रकरणमस्ति दृग्गोचरितं। राज्ये आगामि विधानसभा निर्वाचनानि निध्याय भाजपा दलेन राज्यस्य 94 आसनेषु जनता संपर्क स्थापनोद्देश्यत्वेन प्रवर्तित परिवर्तन यात्रायाः क्रमे बशीरहाट क्षेत्रे परिवर्तन यात्रायां बम्ब विस्फोटकैः विहितं समाक्रमणं, यत्र भाजपा दलस्य 4 कार्यकर्तारः व्रणिताः सूच्यन्ते। भाजपा दलेन अस्याः हिंस्र घटनायाः कृते तृणमूल कांग्रेस दलम् उत्तरदायी इति प्रतिपादितम्।
भाजपाध्यक्षः जेपी नड्डा ह्यः भाजपादलस्य महामन्त्रिणां समुपवेशनं कृतवान्, यस्मिन्नुपवेशने तत्सङ्घटन सम्बन्धितप्रकरणानि आगामि विधानसभा निर्वाचनानि विषयीभूतानि। ध्यातव्यं यदद्य भाजपादलस्य नैकपदाधिकारिणां देहल्यां समुपवेशनं वर्तते, यस्मिन् प्रधानमन्त्री समेताः नैके राष्ट्रपदाधिकारिणः समुपस्थास्यन्ते। विगत दिनेभ्यः भारते कोविड संक्रमणं विरुध्य प्रवर्तिते संगरे भारतस्य प्रयासानां प्रभावः सकारात्मकः सुतरां नयनमार्गम् अवतरति, यत्रैकतो नूतन कोरोना प्रकरणानां संख्या न्यूनीभूता दृश्यन्ते। तत्रैव कोरोना सूच्यौषध वितरणेऽपि देशः सत्वरमग्रे वर्धते, किन्तु महाराष्ट्र केरल सन्निभयोः राज्ययोः नूतन प्रकरणानि सजवं समेध्य चिन्तामेधयन्ति। इंग्लैंडं विरुध्य 25-20 क्रिकेट स्पर्धा श्रृंखलार्थं भारतीय दलस्य संघोषणा संजाता। एतदर्थं ईशान किशनः, सूर्यकुमार यादवः, राहुल तेवतिया च 29 सदस्यात्मके दले चिताः। सर्वाः स्पर्धाः अहमदाबादस्य मोटेरा स्टेडियम इति क्रीडाङ्गणे आयोक्ष्यन्ते। श्रृंखलायाः प्रथमा क्रीडा मार्च 12 भविष्यति। तीव्र कन्दुकक्षेपकस्य भुवनेश्वर कुमारस्यापि प्रत्यावर्तनं श्रृंखलार्थं संजातम्। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनवाभिर्नवाभिर्वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।